नमस्ते प्रिय प्रेक्षकः अथ श्रीमद वेदव्यासेन विरचितायाः श्रीभगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 36तमः श्लोकः अहमत्र पठामि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्धरिष्यसि। अथ श्लोकस्य पदच्छेदः अभि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेन एव व्यजिनं सन्दरिष्यसि। अनन्तरं श्लोकस्य अन्वयः सर्वेभ्यः पापेभ्यः पापकृत्तमः असि चेद् अपि सर्वं वृजिनं ज्ञानप्लवेन सन्दरिष्यसि। अन्ते श्लोकस्य सारांशश्च लोकेषु पापिनः बहवः सन्ति। त्वम् एकाकी भूत्वा एतैः कृतानि पापानि आचरन्नपि ज्ञानसिद्ध्या तस्माद् उग्राद् पापाद् बहिरागन्तुं शक्यते इति श्लोकस्य सारांशः। धन्यवादः।